जाते रुद्रजीवादनोरघोरापापकाजिनि दयान संवादन्तमया गिरिदन्ताविजागजीः जामे गोङ्गिरिदन्तहसे विवर्गतवे शिवाङ्गिरिददां गुरुमाहि पुरुगं जगद शिवेन वजदात्वा गिरिदाजा वदामसि जदानः सर्वमि जगदयक्ष्मगुं सुमनादद राजभोजदधिवक्ता प्रथमो देव्यो विगग अहिं सर्वाञ्जं भयं सर्वाच्च जातु धान्योदराजिः परादु अधोदसाम्रो अरुण उदभ्रो सुमङ्गलः जय जय नको रुद्रा अभितो दिग्सुधृताः सहस्रसो वैकागुहेड ईमहे अजो जो वदर्पति नीलग्रीवो विलोहितः उदैनङ्गोपा अदृशन्नदृशन्नुदहाजः सदृशो मृडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुके नदोजे असहस्वानो हन्तेभ्यो करन्नमः ब्रह्मञ्ज धन्वन समवयोराग्न्योर्जाम याच देहसैकवः परादा भगवो वभ विजयन्दनः कवदिनो विशल्यो वाङ् उद अनेदन्न सजाइकव आपुरशनिगङ्गदिः या देहेदरमे दुष्टमहसे बभूवदेदनो तया मा विश्वतस्त्वमयक्ष्मया वरिभुज हरिदे धन्वनो हेतिरस्मां विणक्तो विश्वतः अदोज एकोदितवारे अस्मान्निदेहितं अवदद्यधनुष्वगुं सहस्राक्षदधे गुदे निहिजहल्यानामुखादिवो नः सुमना भव नमस आयुधायानाददाय जिह्नवे उभाभ्यामुदते नमो बाहुभ्यां तवधन्वने मानो महान्तमुदमानो अर्भकं मान उकान्तमुतमान न उगिदं मानवदिः पितरं भूतमातरं मानः प्रियासन्वो रुद्ररीरिकः मानसो गेदनये मान आयुगिमानो गोगुमानो अवे गुरीरिकः मानो वीरा रुद्रभामिनो वधीरविग्मन्दः सदमित्वा हवामहे नमः सम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवदनं उर्वारुकमिव वन्दनान् मृत्योर्मुखीयमामृतात् त्र्यम्बकं यजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव वन्दनादितो मुखीयमामुदः नमः पार्वतीपतये हर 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 महादेव शंभो।